उत्तराखण्डस्य जोशीमठे स्थितेः समीक्षायै राष्ट्रिय संकट प्रबंधन समितेः समुपवेशनं विधास्यति। मंत्रिमंडलीय सचिवस्य राजीव गौबा इत्येतस्य नेतृत्वे सम्मेलनं आयोजयिष्यते। प्रभावित क्षेत्रेभ्यः निवासिनां सुरक्षितं निष्कासने दुष्प्रभावित गृहाणां ध्वंसने प्राथमिकता प्रदीयते। त्रिपुरा राज्यस्य द्विदिनात्मक यात्रायै अद्य निर्वाचनायोगस्य दलं याति। आगामि विधानसभा निर्वाचन सम्बद्धाः सज्जताः समीक्षिष्यति। राजनैतिक दलानां प्रतिनिधिभिः सम्मेलनं करिष्यति। जगति मंदीति प्रतिसरणस्य आशंका मध्ये भारतस्य अर्थव्यवस्था सुदृढ़ा भविष्यति इति संभाव्यते। विश्व बैंकेन ऐषमः वर्षे भारताय सकल गृहोत्पादे वृद्धेः पूर्वानुमानं समेधितम्। मध्यप्रदेशस्य इंदौरनगरे अद्य आरभते द्विदिवसीय वैश्विक निवेशक शिखर सम्मेलनम्। पञ्चषष्ट्यधिक देशानां त्रिशताधिकाः प्रतिनिधयः सम्मेलने भागग्रहणं करिष्यन्ति। लवणोत्पादनाय सुप्रसिद्धस्य यूक्रेन देशस्य सोलिडार नगरोपरि रूसदेशस्य आधिपत्यम्। नैकेषां जनानां मृत्युः संसूचना। गुवाहाटी नगरे क्रीड्यमानायां क्रिकेट स्पर्धायां भारतेन श्रीलंकादलं 7-6 इति अंकांतरालेन पराभूतम्। एफआईएच पुरुष हॉकी विश्व चषक प्रतियोगितायाः उद्घाटन समारोह अद्य सायं कटकस्य बारामती क्रीडांगणे समायोजयिष्यते। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। मंत्रिमंडलीय सचिवस्य राजीव गौबा इत्येतस्य अध्यक्षतायां राष्ट्रिय संकट प्रबंधन समितिः उत्तराखण्डस्य जोशीमठे स्थितिं समीक्षितवती। मंत्रिमंडलीय सचिवः उक्तवान् यत् प्रभावित क्षेत्रात् निवासिनां सुरक्षितं निष्कासनं अथ दुष्प्रभावितानां गृहाणां सुरक्षितं ध्वंसनं अस्माकं प्राथमिकता अस्ति। सः सविशेषं कथितवान् यत् सम्बद्धाः अधिकारिणः एतत् कार्यं सम्भूय अथ समयबद्धरीत्या समाचरन्तु इति प्रयासः अस्ति। मंत्रिमंडलीय सचिवः उक्तवान् यत् सर्वाणि केन्द्रीय अभिकरणानि आवश्यक सहायतायै उपलब्धाः स्थास्यन्ति। उत्तराखण्डस्य मुख्यः सचिवः जोशीमठस्य वर्तमान स्थिति विषये समितिं विज्ञापितवान्। सः प्रतिपादितवान् यत् प्रभावित परिवाराणां समायोजनाय जोशीमठे अथ पीपल कोटी स्थले साहाय्य आश्रयाणाम् अभिज्ञानं कृतमस्ति। तावत् जोशीमठ औली रज्जु मार्गस्य संचालनं पिनद्धम् अस्ति। जोशीमठ नगरपालिका क्षेत्रं निकषा निर्माण कार्याणि अपि अवरुद्धानि। केन्द्रीय गृहसचिवेन कथितं यत् सीमा प्रबंधन सचिवस्य नेतृत्वे गृहमन्त्रालयस्य एकं उच्चस्तरीयं दलं स्थितेः समीक्षणाय जोशीमठे स्थितम् अस्ति। जोशीमठे भूस्खलनानन्तरं प्रभावित गृहेभ्यः निष्कासनाय प्रक्रिया तीव्रीभूता। अधुना यावत् आहत्य 23-7 गृहेषु क्षतिः वर्तते। एतेषु 80 गृहाणि असुरक्षित क्षेत्रे सन्ति। प्रशासन पक्षतः 31-100 कुटुम्बानां 260-400 सदस्याः विस्थापिताः। प्रभावित कुटुम्बेभ्यः 15 लक्षाधिक धनराशिः वितरितः। चमोली जनपदात् प्रबन्धनानुसारं मंगलवासरं यावत् 9 प्रखण्डानां आहत्य 23-700 गृहेषु क्षतिः अस्ति। मंगलवासरे 37 कुटुम्बाः, ततः पूर्वं 94 कुटुम्बाः विस्थापिताः। अधुना यावत् आहत्य 31-100 कुटुम्बानां 260-400 सदस्याः विस्थापिताः।
निर्वाचनायोगः अद्यारभ्य त्रिपुराराज्यस्य द्विदिवसीय यात्रायाम् अस्ति। मुख्य निर्वाचनायुक्तस्य राजीवकुमारस्य अध्यक्षतायां निर्वाचनायोगस्य 16-सदस्यीय दलम् आगामि विधानसभायाः समीक्षायै अद्य आरभ्य त्रिपुरायां भविष्यति। निर्वाचनायोगस्य अधिकारिणः विभिन्न राजनैतिक दलानां प्रतिनिधिभिः सह मेलनं करिष्यन्ति। त्रिपुरायां फरवरी मासस्य द्वितीये सप्ताहे विधानसभा निर्वाचनानां संभावना अस्ति। जयपुरे अद्य 83तमं अखिल भारतीय पीठासीनाधिकारिणां द्विदिनात्मकं सम्मेलनं आयोज्यमानं अस्ति। उपराष्ट्रपतिः जगदीप धनखड़ वर्यः सम्मेलनस्य उद्घाटन सत्रं संबोधयिष्यति। अवधेयं यत् अखिल भारतीय पीठासीनाधिकारि सम्मेलनं भारतस्य विधायिनिकायानां एका सर्वोच्च संस्था अस्ति, या हि खलु द्विवर्ष पूर्वं स्वीय स्थापनायाः शतवर्षाणि प्रपूरितवती। पीठासीनाधिकारिणां प्रथमं सम्मेलनं गतशताब्द्याः 21तमे वर्षे शिमलानगरे आयोजितम् आसीत्। सम्मेलनमिदं जयपुरे चतुर्धा आयोज्यमानम् अस्ति। अत्रावसरे एका पुस्तक प्रदर्शनी अपि उद्घाटयिष्यते। लोकसभायाः अध्यक्षः राजस्थानस्य मुख्यमंत्री, राज्यसभायाः उपसभापतिः अथ देशस्य विधानसभासनानां पीठासीनाधिकारिणः एतस्मिन् सम्मेलने सहभागं करिष्यन्ति इति संभाव्यते। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः रक्तदुर्गे गतदिने जय हिंद इत्येतां विद्युध्वनि तरंग प्रदर्शनीं समुद्घाटितवान्। अत्रावसरे जनान् संबोधयन् केन्द्रीय गृहमंत्री उक्तवान् यत् विद्युध्वनि तरंग प्रदर्शनीम् अतिरिच्य मातृभूमि नामकम् एकम् अन्यमपि आयोजनं विधास्यते। तत्र सहस्राधिक वर्षस्य भारतीय इतिहासः प्रदर्शितः अस्ति। सः कथितवान् यत् अयं कार्यक्रमः स्वतंत्रतायाः अमृत महोत्सव वर्षे समारभते, अथ एषः भारतस्य ऐतिहासिक स्थलानि सर्वेभ्यः प्रेरणा यात्रात्वेन समारप्स्यते। जब आजादी की शताब्दी मन रही होगी, हमें से बहुत सारे लोग नहीं होंगे इस दुनिया में, परंतु देश होगा, देश कहां होगा, ये तय करने का, ये संकल्प करने का ये समय है, और संकल्प के साथ साथ सिद्धि प्राप्त करने का भी समय है कि हर क्षेत्र में भारत को कहां पहुंचना है। वो जो लक्ष्य हमने तय किया है, ये 25 साल में भारत की 130 करोड़ की जनता के सामूहिक पुरुषार्थ से, सामूहिक संकल्प की शक्ति से इस देश को फिर से एक बार विश्व में सर्वप्रथम बनाने का लक्ष्य हमें सिद्ध करना है। विश्वं यत्र प्रतिसरण व्याप्तेः आशंकायाम् अस्ति, भारतस्य अर्थव्यवस्था अनारतं दृढ़तया सरति। विश्वस्य नैकाः बृहत् संस्थाः एतत् स्वीकुर्वन्ति। विश्वबैंकेन स्वीये अभिनवे वृत्ते ख्यापितं यत् विपरीत परिस्थितौ अपि भारतस्य अर्थव्यवस्था भद्रतरा प्रदर्शनं करोति। विश्वबैंकेन भारताय स्वीय अस्य वर्षस्य सकलगृहोत्पादस्य पूर्वानुमानं 6.5% विवर्ध्य 6.9% कृतम् अस्ति। मध्यप्रदेशस्य इंदौरनगरे अद्यारभ्य द्विदिवसीय वैश्विक निवेशक शिखर सम्मेलनम् आरभते। शिखर सम्मेलनस्य विषयः भविष्यत् सज्जः मध्यप्रदेशः सुनिश्चितः। अस्मिन् सम्मेलने देशस्य 5 शताधिकाः उद्योगपतयः सम्मिलिताः भविष्यन्ति। एतदतिरिच्य 65 देशानां 3 शताधिकाः प्रतिनिधयः अपि सम्मेलने भागं ग्रहीष्यन्ति। शुभारम्भसत्रे सूरीनामदेशस्य राष्ट्रपतिः चन्द्रिका प्रसाद संतोखी अपि, गयानादेशस्य राष्ट्रपतिः डॉ. मोहम्मद इरफानः अली इत्येतयोः सम्बोधनं भविष्यति। अस्मिन् सत्रे विदेशमंत्री एस. जयशंकरः, उद्योगमंत्री पीयूषगोयलः च आभासीय सम्बोधनं करिष्यतः। कार्यक्रमं एतत् राज्यस्य मुख्यमंत्री शिवराज सिंह चौहानः संबोधयिष्यति। निवेशक शिखर सम्मेलने विभिन्न विषयेषु 9 सत्राणि आयोजयिष्यन्ते। रूस सैनिकैः पूर्वी यूक्रेनस्य लवणोत्पादनाय प्रसिद्धनगरं सोलिडार अधिकृतम्। सोलिडार नगरे संघर्षात् परं नैकेषां जनानां मृत्योः संसूचना अस्ति। रूस सेनया नगरमेतत् स्वीय नियन्त्रणे कृतमस्ति। तत्रैव यूक्रेनस्य राष्ट्रपतिना जेलेंस्की इत्यनेन उक्तं
संघर्षे बृहत् संख्यायां रूसी सैनिकाः हताः। निर्वाचनायोगेन नैर्वाचननिकायस्य अवमानना सम्बद्ध प्रकरणेषु पाकिस्तानस्य तहरीके इंसाफ इत्यस्य अध्यक्षः पूर्व प्रधानमंत्री इमरान खानः, फवाद चौधरी, असद उमरः समेत्य दलस्य अन्य सदस्यान् विरुद्धं निगडनस्य प्रपत्रं ख्यापितम्। ह्यस्तन वादश्रवणावधौ पाकिस्तानस्य निर्वाचनायोगेन पीटीआई इति दलस्य नेतृणां याचिका निरस्ता, यस्याम् आयोग समक्षं न गमनस्य अध्यर्थना कृता आसीत्। निर्वाचनायोगेन 50,000 रूप्यकाणां निर्मुक्तिपरं निगडन प्रपत्रं ख्यापितम्। भारत श्रीलंका दलयोः मध्ये एकदिवसीय श्रृंखलायाः प्रथम स्पर्धा भारतदलेन 67 धावनांकैः विजितम्। अस्यां स्पर्धायां श्रीलंकया नाडकं विजित्य कन्दुकक्षेपणम् अद्य चितम्। भारतं पूर्वं क्रीडयता भारतेन 73-30 धावनांकाः समर्जिताः। प्रत्युत्तरे श्रीलंका दलेन 8 क्रीडक हानि पुरस्सरं 6-30 धावनांकाः एव समर्जिताः। FIH पुरुष हॉकी विश्व चषक प्रतियोगितायाः उद्घाटन समारोहः अद्य सायं कटकस्य बाराबती क्रीडांगणे समायोजयिष्यते। उद्घाटन समारोहे अस्मिन् 16 देशानां क्रीडकाः, गणमान्याधिकारिणः, 20,000 प्रेक्षकाश्च सम्मिलिताः भविष्यन्ति। बॉलीवुड इति अभिनय जगतः कलाकाराः अपि उद्घाटन समारोहे स्वीय प्रस्तुतिं प्रस्तोष्यन्ति। इयं हॉकी विश्व चषक प्रतिस्पर्धा 13 जनवरीतः आरब्धा भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।